ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ನವರಾತ್ರಿಯಲ್ಲಿ ಬರುವ ಈ ಷಷ್ಠಿಯು ಅತ್ಯಂತ ಅಪರೂಪವಾದದ್ದು ಮತ್ತು ಶಕ್ತಿಶಾಲಿಯೂ ಹೌದು. ಏಕೆಂದರೆ ಇವತ್ತು ಇಡೀ ದಿನ ಆಯುಷ್ಮಾನ್ ಯೋಗ ಬಂದಿದೆ. ಈ ವಿಶೇಷ ದಿನ ನಾವು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಯಾಗ್ತದೆ, ಆಯುಷ್ಯ ವೃದ್ಧಿಯಾಗ್ತದೆ, ಮೃತ್ಯುದೋಷವು ಪರಿಹಾರವಾಗ್ತದೆ, ಧೈರ್ಯ ಹೆಚ್ಚಾಗುತ್ತದೆ, ಮನಸ್ಸಿನ ಕಿರಿಕಿರಿಗಳು ದೂರವಾಗ್ತವೆ, ಸಕಲ ಪಾಪನಾಶವಾಗ್ತದೆ ಮತ್ತು ಎಲ್ಲಾ ರೀತಿಯ ನಾಗದೋಷದಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ. ಇವತ್ತು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರಿಗೆ ಸುಗಂಧಭರಿತ ಪುಷ್ಪಗಳಾದ ಸುಗಂಧಿ, ಮಲ್ಲಿಗೆ, ಸಂಪಿಗೆ ಮುಂತಾದ ಹೂವುಗಳನ್ನು ಇಡಿ ಮತ್ತು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರಿಗೆ ಅರಶಿನದ ಬೊಟ್ಟನ್ನು ಇಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಶನಿದೇವರ ವಾಹನ ಯಾವುದು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಕಾಕವಾಹನ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಲಲಿತಾ ಗಾಂವ್ಕರ್. ಲಲಿತಾ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಈಗ ಯಾವ ಋತು ನಡೆಯುತ್ತಿದೆ? ಎ ವಸಂತ ಋತು, ಬಿ ಶರದ್ ಋತು, ಸಿ ಹೇಮಂತ ಋತು, ಡಿ ವರ್ಷಾ ಋತು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸುಬ್ರಹ್ಮಣ್ಯ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯಾಯೇ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಆರತಿ ಸ್ಟ್ಯಾಂಡ್ ಅನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಆರತಿ ಸ್ಟ್ಯಾಂಡ್ ಅನ್ನು ಖರೀದಿಸಬಹುದು. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಪ್ರದಮೀಶಪುತ್ರಂ, ಇಷ್ಟಾನ್ನದಂ ಭೂಸುರಕಾಮಧೇನುಂ, ಗಂಗೋದ್ಭವಂ ಸರ್ವಜನಾನುಕೂಲಂ, ಬ್ರಹ್ಮಣ್ಯದೇವಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। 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 इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुम् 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 गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं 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 गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं। गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुम् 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 गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं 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 गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये।